श्री हरिनामाष्टकम्। श्री गणेशाय नमः। श्री केशवाच्युतमुकुन्दरथाङ्गपाणे गोविन्द माधव जनार्दन दानवारे नारायणामरपते त्रिजगन्निवास जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीदेवदेव मधुसूदन सङ्गपाणे दामोदरार्णवनिकेतन कैटभारे विश्वम्भरा भरणभूषितभूमिपाल जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीपद्मलोचन गदाधर पद्मनाभ पद्मेश पद्मपद पावन पद्मपाणे पीताम्बराम्बररुचे रुचिरावतार जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीकान्तकौस्तुभधरार्तिहराब्जपाणे विष्णो त्रिविक्रम महेधर धर्मसेतु वैकुण्ठवास वसुधाधिप वासुदेव जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीनारसिंहनरकान्तककान्तमूर्ते लक्ष्मीपते गरुडवाहन शेषशायिन् केशे प्रणाशन सुकेश किरीटमौले जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीवत्सलाञ्छनसुरार्षभशङ्खपाणे कल्पान्तवारिधि विहार हरे मुरारे यज्ञेश यज्ञमय यज्ञभुगादिदेव जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीराम रावण रिपो रघुवंशकेतो सीतापते दशरथात्मज राजसिंह सुग्रीव मित्र मृगवेदन चापपाणे जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि। श्रीकृष्णवृष्णिवरयादवराधिकेश गोवर्धनोद्धरणकंसविनाशशौरे गोपालवेणुधर पाण्डुसुतैकबन्धो जिह्वे जपेति सततं मधुराक्षराणि जिह्वे जपेति सततं मधुराक्षराणि इत्याष्टकं भगवतः सततं नरो यो नामाङ्कितं पठति नित्यमनन्यचेता विष्णो परं पदमुपैति पुनर्न जातो मातुः पयोधररसं पिबतेह सत्यं मातुः पयोधररसं पिबतेह सत्यं मातुः पयोधररसं पिबतेह सत्यम्। इति श्री परमहंस स्वामिन ब्रह्मानंद विरचितं श्री हरिनामाष्टकं संपूर्णम्।